सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय कराय आन्धय आन्धाय ह्रीं तुष्टां ठः ठः ॐ ह्रीं ऐसिया उस् सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय कराय आन्धय आन्धाय ह्रीं तुष्टां ठः ठः ॐ ह्रीं ऐसिया उस् सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय कराय आन्धय आन्धाय ह्रीं तुष्टां ठः ठः ॐ ह्रीं ऐसिया उस् सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय कराय आन्धय आन्धाय ह्रीं तुष्टां ठः ठः ॐ ह्रीं ऐसिया उस् सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय कराय आन्धय आन्धाय ह्रीं तुष्टां ठः ठः ॐ ह्रीं ऐसिया उस् सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय कराय आन्धय आन्धाय ह्रीं तुष्टां ठः ठः ॐ ह्रीं ऐसिया उस् सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय कराय आन्धय आन्धाय ह्रीं तुष्टां ठः ठः ॐ ह्रीं ऐसिया उस् सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय कराय आन्धय आन्धाय ह्रीं तुष्टां ठः ठः ॐ ह्रीं ऐसिया उस् सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय कराय आन्धय आन्धाय ह्रीं तुष्टां ठः ठः ॐ ह्रीं ऐसिया उस् सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय कराय आन्धय आन्धाय ह्रीं तुष्टां ठः ठः ॐ ह्रीं ऐसिया उस् सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय
सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय कराय आन्धय आन्धाय ह्रीं दुष्टां ठः ठः ॐ ह्रीं एसिया उस् सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय कराय आन्धय आन्धाय ह्रीं दुष्टां ठः ठः ॐ ह्रीं एसिया उस् सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय कराय आन्धय आन्धाय ह्रीं दुष्टां ठः ठः ॐ ह्रीं एसिया उस् सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय कराय आन्धय आन्धाय ह्रीं दुष्टां ठः ठः ॐ ह्रीं एसिया उस् सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय कराय आन्धय आन्धाय ह्रीं दुष्टां ठः ठः ॐ ह्रीं एसिया उस् सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय कराय आन्धय आन्धाय ह्रीं दुष्टां ठः ठः ॐ ह्रीं एसिया उस् सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय कराय आन्धय आन्धाय ह्रीं दुष्टां ठः ठः ॐ ह्रीं एसिया उस् सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय कराय आन्धय आन्धाय ह्रीं दुष्टां ठः ठः ॐ ह्रीं एसिया उस् सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय कराय आन्धय आन्धाय ह्रीं दुष्टां ठः ठः ॐ ह्रीं एसिया उस् सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय कराय आन्धय आन्धाय ह्रीं दुष्टां ठः ठः ॐ ह्रीं एसिया उस् सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत्
उत्सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय कराय आन्धय आन्धाय ह्रीं तुष्टां ठः ठः ॐ ह्रीं एसिया उत्सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय कराय आन्धय आन्धाय ह्रीं तुष्टां ठः ठः ॐ ह्रीं एसिया उत्सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय कराय आन्धय आन्धाय ह्रीं तुष्टां ठः ठः ॐ ह्रीं एसिया उत्सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय कराय आन्धय आन्धाय ह्रीं तुष्टां ठः ठः ॐ ह्रीं एसिया उत्सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय कराय आन्धय आन्धाय ह्रीं तुष्टां ठः ठः ॐ ह्रीं एसिया उत्सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय कराय आन्धय आन्धाय ह्रीं तुष्टां ठः ठः ॐ ह्रीं एसिया उत्सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय कराय आन्धय आन्धाय ह्रीं तुष्टां ठः ठः ॐ ह्रीं एसिया उत्सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय कराय आन्धय आन्धाय ह्रीं तुष्टां ठः ठः ॐ ह्रीं एसिया उत्सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय कराय आन्धय आन्धाय ह्रीं तुष्टां ठः ठः ॐ ह्रीं एसिया उत्सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय कराय आन्धय आन्धाय ह्रीं तुष्टां ठः ठः ॐ ह्रीं एसिया उत्सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय
स्तम्भय मोहय मोहय मूकवत् कार्याय कराय आन्धय आन्धाय क्रीं दुष्टां ठः ठः ॐ ह्रीं एसिया उस् सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय
स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय कराय आन्धय आन्धाय ह्रीं तुष्टां ठः ठः ॐ ह्रीं एसिया सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय कराय आन्धय आन्धाय ह्रीं तुष्टां ठः ठः ॐ ह्रीं एसिया सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय कराय आन्धय आन्धाय ह्रीं तुष्टां ठः ठः ॐ ह्रीं एसिया सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय कराय आन्धय आन्धाय ह्रीं तुष्टां ठः ठः ॐ ह्रीं एसिया सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय कराय आन्धय आन्धाय ह्रीं तुष्टां ठः ठः ॐ ह्रीं एसिया सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय कराय आन्धय आन्धाय ह्रीं तुष्टां ठः ठः ॐ ह्रीं एसिया सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय कराय आन्धय आन्धाय ह्रीं तुष्टां ठः ठः ॐ ह्रीं एसिया सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय कराय आन्धय आन्धाय ह्रीं तुष्टां ठः ठः ॐ ह्रीं एसिया सर्वे दुष्टां स्तम्भय स्तम्भय मोहय मोहय मूकवत् कार्याय कराय आन्धय आन्धाय
सर्व